शृणु वक्ष्यामि हे वत्स कवचं स च दुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिष्ट यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्ता मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्वृत्ता भद्रकालिका यद्वृत्ता हि महेन्द्रश्च सम्प्राप्य कमलालयां यद्धृत्ता च महायोद्धा बाणशत्रुभयङ्करः यद्वृत्ता शिवतुल्यश्च दुर्वासां ज्ञानिनां वरः दुर्गे ते चतुर्दश्च स्वाहान्तो मे शिरोवतु मन्त्रषोडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च गृहणेश्च मुनेर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठञ्चु मन्त्रपातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीं इति पृष्ठं च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां पातु प्राकृति पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला उत्तरे वैष्णवी पातु तथेशान्यां शिवप्रिया जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्सं कवचं स च दुर्लभं तस्यैकस्मै न दातव्यं प्रव्यक्तं च कस्यचित् गुरुभ्यभ्यर्च विधैव स्त्रालालङ्कं च चन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्यामुष्टप्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षणजपेनैव सिद्धमेद्भवेद्ध्रुवं लोके च सिद्धकवचो नावासीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नौ विषेज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि तात सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विष्णुतुल्योद्भवेद्ध्रुवम् ॐ नम इति शृणु वक्ष्यामि हे वत्स कवचं स च दुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिष्ट यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्ता मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्वृत्ता भद्रकालिका यद्वृत्ता हि महेन्द्रश्च सम्प्राप्य कमलालयां यद्वृत्ता च महायोद्धा बाणशत्रुभयङ्करः यद्वृत्ता शिवतुल्यश्च दुर्वासां ज्ञानिनां वरः दुर्गे ते चतुर्दश्च स्वाहान्तो मे शिरोवतु मन्त्रषोडक्षरोऽयं च भक्तानां कल्पपादपः विचारो नास्ति वेदे च गृहणेश्च मुनेर्मुने
मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठञ्चु मन्त्रपातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीं इति पृष्ठञ्च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां पातु प्राकृति पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला उत्तरे वैष्णवी पातु तथेशान्यां शिवप्रिया जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्सं कवचं स च दुर्लभं तस्यैकस्मिन् दातव्यं प्रव्यक्तं च कस्यचित् गुरुभ्यभ्यर्च विधिवस्त्रालालङ्कं च चन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्यांश्च यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षणजपेनैव सिद्धमेद्भवेद्ध्रुवं लोके च सिद्धकवचो नावासीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषेज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि तात्सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विष्णुतुल्योद्भवेद्ध्रुवम् ॐ नम इति शृणु वक्ष्यामि हे वत्स कवचं स च दुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिष्ट यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्ता मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्वृत्ता भद्रकालिका यद्वृत्ता हि महेन्द्रश्च सम्प्राप्य कमलालयां यद्वृत्ता च महायोद्धा बाणशत्रुभयङ्करः यद्वृत्ता शिवतुल्यश्च दुर्वासां ज्ञानिनां वरः दुर्गे ते चतुर्दश्च स्वाहान्तो मे शिरोवतु मन्त्रषोडक्षरोऽयञ्च भक्तानां कल्पपादपः विचारो नास्ति वेदे च गृहणेश्च मुनेर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठञ्चु मन्त्रपातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीं इति पृष्ठञ्च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां पातु प्राकृति पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला उत्तरे वैष्णवी पातु तथेशान्यां शिवप्रिया जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्सं कवचं स च दुर्लभं तस्यैकस्मिन् दातव्यं प्रव्यक्तं च कस्यचित्
गुरुभ्यभ्यर्च विधिवस्त्रालालङ्कं च चन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्यांश्च यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षणजपेनैव सिद्धमेद्भवेद्ध्रुवम् लोके च सिद्धकवचो नावासीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषेज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि तात्सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विष्णुतुल्योद्भवेद्ध्रुवम् ॐ नम इति शृणु वक्ष्यामि हे वत्स कवचं स च दुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा त्रिपुरारिश्च यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्ता मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्वृत्ता भद्रकालिका यद्वृत्ता हि महेन्द्रश्च सम्प्राप्य कमलालयां यद्वृत्ता च महायोद्धा बाणशत्रुभयङ्करः यद्वृत्ता शिवतुल्यश्च दुर्वासां ज्ञानिनां वरः दुर्गे ते चतुर्दश्च स्वाहान्तो मे शिरोवतु मन्त्रषोडक्षरोऽयञ्च भक्तानां कल्पपादपः विचारो नास्ति वेदे च गृहणेश्च मुनेर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठञ्चु मन्त्रपातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीं इति पृष्ठञ्च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां पातु प्राकृति पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला उत्तरे वैष्णवी पातु तथेशान्यां शिवप्रिया जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्सं कवचं स च दुर्लभम् तस्यैकस्मिन् दातव्यं प्रव्यक्तं च कस्यचित् गुरुभ्यभ्यर्च विधिवस्त्रालालङ्कं च चन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्यांश्च प्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षणजपेनैव सिद्धमेद्भवेद्ध्रुवम् लोके च सिद्धकवचो नावासीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषेज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि तात्सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विष्णुतुल्योद्भवेद्ध्रुवम् ॐ नम इति शृणु वक्ष्यामि हे वत्स कवचं स च दुर्लभम् श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यं च कृपया पुष्करे पुरा
त्रिपुरारिष्ट यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्ता मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्वृत्ता भद्रकालिका यद्वृत्ता हि महेन्द्रश्च सम्प्राप्य कमलालयां यद्वृत्ता च महायोद्धा बाणशत्रुभयङ्करः यद्वृत्ता शिवतुल्यश्च दुर्वासां ज्ञानिनां वरः दुर्गे ते चतुर्दश्च स्वाहान्तो मे शिरोवतु मन्त्रषोडक्षरोऽयञ्च भक्तानां कल्पपादपः विचारो नास्ति वेदे च गृहणेश्च मुनेर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठञ्चु मन्त्रपातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं ह्रीं श्रीं क्लीं इति पृष्ठञ्च पातु मे सर्वतः सदा ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम् ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा प्राच्यां पातु प्राकृति पातु वह्नो च चण्डिका दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला उत्तरे वैष्णवी पातु तथेशान्यां शिवप्रिया जले स्थले चान्तरिक्षे पातु मां जगदम्बिका इति ते कथितं वत्सं कवचं स च दुर्लभं तस्यैकस्मिन् दातव्यं प्रव्यक्तं च कस्यचित् गुरुभ्यभ्यर्च विधैव स्त्रालालङ्कं च चन्दनैः कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः स्नाने च सर्वतीर्थानां पृथिव्यांष्टप्रदक्षिणे यत्फलं लभते लोकस्तदेतद्धारणे मुने पञ्चलक्षणजपेनैव सिद्धमेद्भवेद्ध्रुवं लोके च सिद्धकवचो नावासीदति सङ्कटे न तस्य मृत्युर्भवति जले वह्नो विषेज्वरे जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी यदि तात सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम् विष्णुतुल्योद्भवेद्ध्रुवम् ॐ नम इति शृणु वक्ष्यामि हे वत्स कवचं स च दुर्लभं श्रीकृष्णेनैव कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं पूर्वं धर्माय जाह्नवीतटे धर्मेण दत्तं मह्यञ्च कृपया पुष्करे पुरा त्रिपुरारिष्ट यद्धृत्वा जघान त्रिपुरं पुरा ममोच ब्रह्मा यद्धृत्ता मधुकैटभयोर्भयात् संजहार रक्तबीजं यद्वृत्ता भद्रकालिका यद्वृत्ता हि महेन्द्रश्च सम्प्राप्य कमलालयां यद्वृत्ता च महायोद्धा बाणशत्रुभयङ्करः यद्वृत्ता शिवतुल्यश्च दुर्वासां ज्ञानिनां वरः दुर्गे ते चतुर्दश्च स्वाहान्तो मे शिरोवतु मन्त्रषोडक्षरोऽयञ्च भक्तानां कल्पपादपः विचारो नास्ति वेदे च गृहणेश्च मुनेर्मुने मन्त्रग्रहणमात्रेण विष्णुतुल्यो भवेन्नरः मम वक्त्रं सदा पातु ॐ दुर्गायै नमोऽन्तकः ॐ दुर्गे इति कण्ठञ्चु मन्त्रपातु सदा मम ॐ ह्रीं श्रीमिति मन्त्रोऽयं स्कन्धं पातु निरन्तरं
ह्रीं श्रीं क्लीं इति पृष्ठं च पातु मे सर्वतः सदा। ह्रीं मे वक्षस्थले पातु हंसं श्रीमिति सन्ततम्। ऐं श्रीं ह्रीं पातु सर्वाङ्गं स्वप्ने जागरणे सदा। प्राच्यां पातु प्राकृति पातु वह्नो च चण्डिका। दक्षिणे भद्रकाली च नैऋत्यां च महेश्वरी। वारुण्यां पातु वाराही वायव्यां सर्वमङ्गला। उत्तरे वैष्णवी पातु तथेशान्यां शिवप्रिया। जले स्थले चान्तरिक्षे पातु मां जगदम्बिका। इति ते कथितं वत्सं कवचं स च दुर्लभं। तस्यैकस्मिन् दातव्यं प्रव्यक्तं च कस्यचित्। गुरुभ्यभ्यर्च विधिवस्त्रालालङ्कं च चन्दनैः। कवचं धारयेद्यस्तु सोऽपि विष्णुर्न संशयः। स्नाने च सर्वतीर्थानां पृथिव्यांश्च यत्फलं लभते लोकस्तदेतद्धारणे मुने। पञ्चलक्षणजपेनैव सिद्धमेद्भवेद्ध्रुवं। लोके च सिद्धकवचो नावासीदति सङ्कटे। न तस्य मृत्युर्भवति जले वह्नौ विषेज्वरे। जीवन्मुक्तो भवेत् सोऽपि सर्वसिद्धीश्वरीश्वरी। यदि तात्सिद्धकवचो विष्णुतुल्यो भवेद्ध्रुवम्। विष्णुतुल्योद्भवेद्ध्रुवम्। ॐ नमः इति।